प्रविश्य तु महारण्यम्। प्रविश्य तु महारण्यम्। प्रविश्य तु महारण्यम्। रामो राजीवलोचनः। रामो राजीवलोचनः। रामो राजीवलोचनः। विराधं राक्षसं हत्वा। विराधं राक्षसं हत्वा। विराधं राक्षसं हत्वा। शरभङ्गं ददर्शः। शरभङ्गं ददर्शः। शरभङ्गं ददर्शः। அடுத்தது सुतीक्ष्णं चाप्यगस्त्यं च। सुतीक्ष्णं चाप्यगस्त्यं च। सुतीक्ष्णं चाप्यगस्त्यं च। अगस्त्यभ्रातरं तथा। अगस्त्यभ्रातरं तथा। अगस्त्यभ्रातरं तथा। अगस्त्यवचनाच्चैव। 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 जग्राहैन्द्रं शरासनम्। जग्राहैन्द्रं शरासनम्। जग्राहैन्द्रं शरासनम्। அடுத்தது ஹரிணி। खड्गं च परमप्रीतः। Again repeat பண்ண முடியுமா? खड्गं च परमप्रीतः। खड्गं च परमप्रीतः। खड्गं च परमप्रीतः। तूणी चाक्षयसहायकौ। तूणी चाक्षयसहायकौ। तूणी चाक्षयसहायकौ। वसतस्तस्य रामस्य। वसतस्तस्य रामस्य। वसतस्तस्य रामस्य। वने वनचरैः सह। वने वनचरैः सह। वने वनचरैः सह। ऋषयो अभ्यागमन् सर्वे। ऋषयोऽभ्यागमन् सर्वे। ऋषयोऽभ्यागमन् सर्वे। वधायासुररक्षसाम्। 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 स तेषां प्रतिशुश्राव। स तेषां प्रतिशुश्राव। स तेषां प्रतिशुश्राव। राक्षसानां तदा वने। राक्षसानां तदा वने। राक्षसानां तदा वने। அடுத்தது கேசவ்। प्रतिज्ञातश्च रामेण। प्रतिज्ञातश्च रामेण। प्रतिज्ञातश्च रामेण। वधः संयति रक्षसाम्। वधः संयति रक्षसाम्। वधः संयति रक्षसाम्। ऋषीणाम् अग्निकल्पानाम्। ऋषीणाम् अग्निकल्पानाम्। ऋषीणाम् अग्निकल्पानाम्। दण्डकारण्यवासिनाम्। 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 तेन तत्रैव वसता। तेन तत्रैव वसता। तेन तत्रैव वसता। जनस्थाननिवासिनी। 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 विरूपिता शूर्पणखा। विरूपिता शूर्पणखा। विरूपिता शूर्पणखा। राक्षसी कामरूपिणी। राक्षसी कामरूपिणी। राक्षसी कामरूपिणी। அடுத்தது திரிவிக்ரம் கேசவன்। QRST அப்புறம் எத்தனை வரும்? ततः शूर्पणखा वाक्यात्। ततः शूर्पणखा वाक्यात्। ततः शूर्पणखा वाक्यात्। उद्युक्तान् सर्वराक्षसान्। उद्युक्तान् सर्वराक्षसान्। उद्युक्तान् सर्वराक्षसान्। खरं त्रिशिरसं चैव। खरं त्रिशिरसं चैव। खरं त्रिशिरसं चैव दूषणं चैव राक्षसम् दूषणं चैव राक्षसम् दूषणं चैव राक्षसम्। निजघानरणे रामः निजघानरणे रामः निजघानरणे रामः तेषां चैव पदानुगान् तेषां चैव पदानुगान् तेषां चैव पदानुगान्। वने तस्मिन् निवसता वने तस्मिन् निवसता वने तस्मिन् निवसता। जनस्थाननिवासिनां जनस्थाननिवासिनां जनस्थाननिवासिनां। அடுத்தது श्रवण संजय। रक्षसां निहतान्यासन् रक्षसां निहतान्यासन् रक्षसां निहतान्यासन्। सहस्राणि चतुर्दश सहस्राणि चतुर्दश सहस्राणि चतुर्दश। ततो ज्ञातिवधं श्रुत्वा ततो ज्ञातिवधं श्रुत्वा ततो ज्ञातिवधं श्रुत्वा। रावणः क्रोधमूर्छितः रावणः क्रोधमूर्छितः रावणः क्रोधमूर्छितः। எல்லாருக்கும் ரக்ஷசாம் सहायं वरयामास सहायं वरयामास सहायं वरयामास। मारीचं नाम राक्षसं मारीचं नाम राक्षसं मारीचं नाम राक्षसं। वार्यमानः सुबहुषः वार्यमानः सुबहुषः वार्यमानः सुबहुषः। मारीचेन स रावणः मारीचेन स रावणः मारीचेन स रावणः। அடுத்தது எஸ் எம் ராகவன்। न विरोधो बलवता न विरोधो बलवतां न विरोधो बलवता बलवता वा बलवतामा अडिन् बलवता। क्षमो रावणतेन ते क्षमो रावणतेन ते क्षमो रावणतेन ते। அநாதிருத்ய து தத்வாக்யம் அடியேன் இன்னொரு வாட்டி சொல்ல முடியுமா? அநாதிருத்ய து தத்வாக்யம் அநாதிருத்ய து தத்வாக்யம் அநாதிருத்ய து தத்வாக்யம்। ராவணः காலச்சோதிதः रावणः कालचोदितः रावणः कालचोदितः। जगाम सह मारीचः जगाम सह मारीचः जगाम सह मारीचः। तस्याश्रमपदं तदा तस्याश्रमपदं तदा तस्याश्रमपदं तदा। तेन मायाविना दूरम् तेन मायाविना दूरम् तेन मायाविना दूरम्। अपवाह्य नृपात्मजौ अपवाह्य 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 नृपात्मजौ नृपात्मजौ नृपात्मजौ। जहार भार्यां रामस्य जहार भार्यां रामस्य जहार भार्यां रामस्य। वृद्धं हत्वा जटायुषम् वृद्धं हत्वा जटायुषम् वृद्धं हत्वा जटायुषम्। गृध्रं च निहतं दृष्ट्वा गृध्रं च निहतं दृष्ट्वा गृध्रं च निहतं दृष्ट्वा। कृतां श्रुत्वा च मैथिलीम् कृतां श्रुत्वा च मैथिलीम् कृतां श्रुत्वा च मैथिलीम्। राघवः शोकसन्तप्तः राघवः शोकसन्तप्तो। सन्तप्तः राघवः शोकसन्तप्तः। विललापाकुलेन्द्रियः विललापाकुलेन्द्रियः विललापाकुलेन्द्रियः। ततस्तेनैव शोकेन ततस्तेनैव शोकेन ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम् गृध्रं दग्ध्वा जटायुषम् गृध्रं दग्ध्वा जटायुषम्। அடுத்து ஸ்ரீமாலோலன். மார்கமானோ வனே சீதாம் மார்கமானோ வனே சீதாம் मार्गमानो वने सीतां मार्गमानो वने सीतां राक्षसं सन्ददर्शः राक्षसं सन्ददर्शः राक्षसं सन्ददर्शः। कबन्धं नाम रूपेण कबन्धं नाम रूपेण कबन्धं नाम रूपेण विकृतं घोरदर्शनम् विकृतं घोरदर्शनम् विकृतं घोरदर्शनम्। तन्निहत्य महाबाहुः तं निहत्य महाबाहुः तं निहत्य महाबाहुः। ददाह स्वर्गतश्च सः ददाह स्वर्गतश्च सः ददाह स्वर्गतश्च सः। सचास्य कथयामास सचास्य कथयामास सचास्य कथयामास। शबरीं धर्मचारिणीं शबरीं धर्मचारिणीं शबरीं धर्मचारिणीं। श्रीराम। श्रमणां धर्मनिपुणां श्रमणां धर्मनिपुणां श्रमणां धर्मनिपुणाम्। अभिगच्छेति राघव अभिगच्छेति राघव अभिगच्छेति राघव। सोऽभ्यगच्छन् महातेजाः सोऽभ्यगच्छन् महातेजाः सोऽभ्यगच्छन् महातेजाः। शबरीं शत्रुसूदनः शबरीं शत्रुसूदनः शबरीं शत्रुसूदनः। शबर्या पूजितः सम्यक् शबर्या पूजितः सम्यक् शबर्या पूजितः सम्यक्। रामो दशरथात्मजः रामो दशरथात्मजः रामो दशरथात्मजः। पम्पातीरे हनुमता पम्पातीरे हनुमता पम्पातीरे हनुमता। सङ्गतो वानरेणः सङ्गतो वानरेणः सङ्गतो वानरेणः। அடுத்தது त्रिविक्रमन्। ஹனுமத்வசனாச்சைவ அடியன் நான் சொல்லிட்டேன். அடியன் நீ சொல்லிட்டியா? ஓ நீதான் சொல்லியாச்சா. அப்ப அடுத்தது மஞ்சுரஸ்ரீ. ஹனுமத்வசனாச்சைவ हनुमद्वचनाच्चैव हनुमद्वचनाच्चैव। सुग्रीवेण समागतः सुग्रीवेण समागतः सुग्रीवेण समागतः। सुग्रीवाय च तत्सर्वम् सुग्रीवाय च तत्सर्वम् सुग्रीवाय च तत्सर्वम्। संशद्रामो महाबलः शंसद्रामो महाबलः शंसद्रामो महाबलः। आदितस्तद्यथावृत्तम् आदितस्तद्यथावृत्तम् आदितस्तद्यथावृत्तम्। सीतायाश्च विशेषतः सीतायाश्च विशेषतः सीतायाश्च विशेषतः। सुग्रीवश्चापि तत्सर्वम्। सुग्रीवश्चापि तत्सर्वम्। सुग्रीवश्चापि तत्सर्वम्। श्रुत्वा रामस्य वानरः। श्रुत्वा रामस्य वानरः। श्रुत्वा रामस्य वानरः। विदुषी, விதுஷி இந்த கடைசி ரெண்டு ஸ்லோகத்தையும் இன்னொரு சொல்லுவான். ஹனுமத்வச்சனாச்சைவ। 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 சுக்ரீவேண சமாகதः। सुग्रीवेण समागतः। सुग्रीवेण समागतः। सुग्रीवाय च तत्सर्वम्। सुग्रीवाय च तत्सर्वम्। सुग्रीवाय च तत्सर्वम्। शंसद्रामो महाबलः। शंसद्रामो महाबलः। शंसद्रामो महाबलः। आदितस्तद्यथावृत्तम्। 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 सीतायाश्च विशेषतः। सीतायाश्च विशेषतः। सीतायाश्च विशेषतः। सुग्रीवश्चापि तत्सर्वम्। सुग्रीवश्चापि तत्सर्वम्। सुग्रीवश्चापि तत्सर्वम्। श्रुत्वा रामस्य वानरः। श्रुत्वा रामस्य वानरः। श्रुत्वा रामस्य वानरः। எல்லாரும் சொல்லியாச்சா? कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।